ಅತ್ಯಂತ ಮಹಿಮೆಯುಳ್ಳ ಶಿವಸಹಸ್ರನಾಮವನ್ನು ಕಲಿತಾ ಇದ್ದೀವಿ ಈಗಾಗಲೇ ನಾವು ಅರವತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಕಲಿತು ಮುಗಿಸಿದ್ದೀವಿ ಈಗ ಮುಂದಿನ ಶ್ಲೋಕಗಳಿಗೆ ಹೋಗೋಣ ಸರ್ವತೂರ್ಯ ನಿನಾದೀಚ ಸರ್ವತೂರ್ಯಾದೀಚ ಸರ್ವಾತೋದ್ಯ ಪರಿಗ್ರಹ द्यपरिग्रहः व्यालरूपो गुहावासी व्यालरूपो गुहावासी गुहो मालीतरङ्गवित् गुहो मालीतरङ्गवित् सर्वतूर्यनिनादि च सर्वातोऽद्यपरिग्रहः ವ್ಯಾಲರೂಪೋ ಗುಹಾವಾಸಿ ಗುಹೋ ಮಾಲೀ ಕಾಲದೃಕ್ ಕರ್ಮ ಸರ್ವಂಧ ವಿಮೋಚಕ ಇಲ್ಲಿ ಸಿಂಗಲ್ ಲೈನಲ್ಲಿದೆ ನಾವು ಬಿಡಿಸ್ಕೋಬೇಕು ಅಂದರೆ ತ್ರಿ ದಶಸ್ತ್ರೀ ಕಾಲದೃಕ್ ಅಲ್ಲಿಗೆ ನಿಲ್ಸ್ಕೋಬೋದು ಕರ್ಮ ಸರ್ವಂಧ ವಿಮೋಚಕ ಅಲ್ಲಿಗೆ ತಗೋಬೋದು ಆ್ಯಕ್ಚುಲಾಗಿ ಇದು ಸಿಂಗಲ್ ಲೈನಲ್ಲೇ ಹೇಳಿದ್ರೆ ಕರೆಕ್ಟಾಗಿ ಬರುತ್ತೆ ಇಲ್ಲ ಅಂದರೆ ಎಲ್ಲೆಲ್ಲೋ ನಿಲ್ಸಿದ್ರೆ ಪದಗಳು ತಪ್ಪಾಗಿ ಉಚ್ಚಾರಣೆಯಾಗುವ ಸಂಭವ ಇರುತ್ತೆ ತ್ರಿ ದಶಸ್ತ್ರಿ ಕರ್ಮ ಸರ್ವ ಬಂಧ ವಿಮೋಚನಃ ಈ ರೀತಿ ಹೇಳಬೇಕು ಬಂಧನಸ್ತ್ವ ಸುರೇಂದ್ರಾಣ ಬಂಧನಸ್ತ್ವ ಸುರೇಂದ್ರಾಣ अतुल् युधिशत्रुविनाशनः युधिशत्रुविनाशनः त्रिदशस्त्रिकालदृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधिशत्रुविनाशनः सांख्यप्रसादो दुर्वासाः सांख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः सर्वसाधुनि सेवितः प्रस्कन्दनो विभागज्ञो प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् अतुल्यो यज्ञभागवित् सांख्यप्रसादो दूर्वासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासस्सर्वचारी सर्ववासः सर्वचारी दुर्वासा वासवो मरः दुर्वासा वासवो मरः हैमो हेमकरोयज्ञः हैमो हेमकरो यज्ञः सर्वधारीधरोत्तमः सर्वधारी धरोतमः सर्ववासः सर्वचारी दुर्वासावासवोमरः हैमो हेमकरो यज्ञः सर्वधारीधरोतमः लोहिताक्षो महाक्षश्च लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः विजयाक्षो विशारदः सङ्ग्रहो निग्रहः कर्ता सङ्ग्रहो निग्रहः कर्ता सर्पचीरनिवासनः सर्पचीरनिवासनः लोहिताक्षो महाक्ष्य महाक्षश्च लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः विजयाक्षो विशारदः सङ्ग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च मुख्यो मुख्यश्च देहश्च काहलिस्सर्वकामदः काहलिस्सर्वकामदः सर्वकासप्रसादश्च सर्वकासप्रसादश्च सुबलोबलरूपदृत् सुबलोबलरूपदृत् मुख्यो मुख्यश्च देहश्च काहली काहलिस्सर्वकामदः सर्वकासप्रसादश्च सुबलो बलरूपधृत सर्वकामवरश्चैव सर्वकामवरश्चैव सर्वदः सर्वतोमुकः सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च आकाशनिर्विरूपश्च निपाति ह्यवशः कगः निपाति ह्यवशःखः सर्वकामवरश्चैव सर्वदः सर्वतोमुकः आकाशनिर्विरूपश्च निपाति ह्यवशःख <coughs> रौद्ररूपों शूरादित्यो रौद्ररूपो ो बहुरश्मिः वर्षसि बहुरश्मिः वर्षसि वसुवेगो महावेगो वसुवेगो महावेगो मनोवेगो निशाचरः मनोवेगो निशाचरः रौद्ररूपों शूरादित्यो बहुरश्मिस्सु वर्षसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी सर्ववासी श्रियावासी उपदेशकरोकरः उपदेशकरोकरः मुनिरात्मनिरालोकः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः संभग्नश्च सहस्रदः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च पक्षी च पक्षरूपश्च अतिदीप्तो विशां पतिः अतिदीप्तो विशां पतिः उन्मादो मदनः कामो उन्मादो मदनः कामो ह्यश्वत्तोर्थकरो यशः ह्यश्वत्तोर्थकरो यशः पक्षी च पक्षरूपश्च अतिदीप्तो विशां पतिः उन्मादो मदनः कामो यश्वत् तोर्त करो यशः यश्वत् तोर्त करो यशः